ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ आमां मित्रावरुणेह रक्षतङ्कुलाय यद्विश्वजन्मान आगन् अजकावन्दुर्दृशीकन्तिरोदाधे मां पद्ये नरपसा विदत्सरुः यद्विजामन्पदोषिवन्दानं भुवादष्ठीवन्तौ परिकुल्फौ च देहात् अग्निष्टच्छोचन्नपबाधतामितो मां पद्ये नरपसा विदत्सरुः यत्सल्मलौ भवाति यन्नदीषु यदोषाधीभ्यः परिजायाते विषम् विश्वे देवानिरितस्तत्सुवन्तु मां पद्ये नरपसा विदत्सरुः याः प्रवतो निवत उद्वत उदन्वतीरनुदकाश्च याः ता अस्मभ्यं पयासा पिन्वमानाः शिवा देवीराशिपदा भावन्तु सर्वा नद्यो अशिविदा भावन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।